ഹരി ഓം. ശ്രീമദ് നാരായണീയം 88ാവത് ദശകം. ലീലാവിലാസവർണ്ണനം. പ്രാഗേവാചാര്യപുത്രാ ഹൃതിനിശമനയാ സ്वीयषट्सूनुवीक्षां काङ्क्षन्त्या माधुरुक्त्या सुतलभुवि बलिं प्राप्यतेनार्चितस्त्वं धातुशापात् हिरण्यान्वितकशिपु भवान् सौरिजान् कंसभग्नान् आनीयैनान् प्रदर्श्य स्वपदं मनयथाः पूर्वपुत्रान् मरीचेः। श्रुतदेव इति श्रुतं द्विजेन्द्रं बहुलास्वं नृपतिं च भक्तिपूर्णं युगपत्वमनुगृहीतु कामः मिथिलां प्रापित तापसैः समेतः। गच्छन् द्विमूर्तिरुभयोर्युगपन्निकेतम् एकेन भूरि विभवैर्विहितोपचारः अन्येन तद्धिनभृतैश्च फलौ धनाद्यैः तुल्यं प्रसेदिथ ददाथ च मुक्तिमाभ्याम्। भूयोऽथ द्वारवत्यां द्विजतनयमृतिं तत्प्रलापानपि त्वं को वा दैवं निरुन्ध्यात् इति किल कथयन् विश्ववोढाप्यसोढाः। जिष्णोर्गर्वं विनेतुं त्वयि मनुजधिया कुण्ठितां चास्य बुद्धिं तत्त्वारूढां विधातुं परमथमपद प्रेक्षणेनेति मन्ये। नष्टाष्टास्य पुत्राः पुनरपि तव तूपेक्षया कष्टवादः स्पष्टो जातो जनानाम् अथ तदवसारे द्वारकाम् आपपार्थः। मैत्र्या तत्रोषितोऽसौ नवमसुतमृतौ विप्रवर्य प्ररोदं श्रुत्वा चक्रे प्रतिज्ञाम् अनुपहृतसुतः सन्निवेक्ष्ये कृशानुम्। मानीसत्वामपृष्ट्वा द्विजनिलयगतो भानजालैर्महास्त्रैः रुन्धानः सूतिगेहं पुनरपि सहसा दृष्टनष्टे कुमारे। यां यामैन्द्रीं तथान्याः सुरवरनगरीर्विद्यया साध्यसद्यो मोघोद्योगः पतिष्यन् हुतभुजि भवता सस्मितं वारितोऽभूत्। सार्धं तेन प्रदीचीं दिशमतिजविना स्यन्दनेनाभियातः लोकालोकं व्यतीतस्तिमिरभरमथो चक्रधाम्ना निरुन्धन्। चक्रां सुक्लिष्टदृष्टिं स्थितमथ विजयं पश्य पश्येति वारां पारे त्वं प्राददर्शः किमपि हि तमसां दूरदूरं पदन्ते। तत्रासीनं भुजङ्गाधिप शयनतले दिव्यभूषायुधाद्यैः आवीतं पीतचेलं प्रतिनवजलद श्यामलं श्रीमदङ्गम्। मूर्तीनामीशितारं परमिह तिसृणाम् एकमर्थं श्रुतीनां त्वामेव त्वं परात्मन् प्रियसखसहितो नेमिथ
क्षेमरूपम् युवां मामेव द्वावधिकविवृत्तान्तर्हिततया विभिन्नौ सन्द्रष्टुं स्वयमहमहार्षं द्विजसुतान् नयेतं द्रागेतान् इति खलु वितीर्णान् पुनरमून् द्विजायादायाधाः प्रणुतमहिमा पाण्डुजनुषा एवं नानाविहारैर्जगदभिरमयन् वृष्णिवंशं प्रपुष्णन् ईजानो यज्ञभेदैरतुलविघृतिभिः प्रीणयन्नेणनेत्राः भूभारक्षेपदम्भात् पतकमलजुषां मोक्षणायावतीर्णः पूर्णं ब्रह्मैव साक्षात् यदुषु मनुजथारूषितस्त्वं व्यलासीः प्रायेण द्वारवद्याम् अवृतत् अयि तदा नारदस्त्वद्रसार्द्रः तस्माल्लेभे कदाचित् खलु सुकृतनिधिः त्वत्पिता तत्त्वबोधम् भक्तानामग्रयायी स च खलु मतिमान् उद्धवस्त्वत्त एव प्राप्तो विज्ञानसारं स किल जनहिताय अधुनास्ते भदर्याम् सोऽयं कृष्णावतारो जयति तव विभो यत्र सौहार्दभीति स्नेहद्वेषानुराग प्रभृतिभिः अतुलैरस्रमैर्योगभेदैः आर्तिं तीर्त्वा समस्ताम् अमृतपदमगुः सर्वतः सर्वलोकाः सत्वं विश्वार्थिशान्त्यै पवनपुरपते भक्तिपूत्यै च भूयाः पवनपुरपते भक्तिपूर्त्यै च भूयाः पवनपुरपते भक्तिपूर्त्यै च भूयाः श्री गुरुवायूरप्प चरणौ शरणं गोपिका जीवनस्मरणं गोविन्द गोविन्द श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः।